जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। नमस्करोमि मदीयान् प्रियदर्शकान् समान् भवतः संस्कृतप्रियबान्धवान्। अद्य बहूनां दिनानाम् अनन्तरम् अस्माकं संस्कृतम् इति प्रकल्पम् आदाय युष्माकं पुरतः आत्मानं व्यक्तीकुर्वन् अस्मि। अहं तावत् युष्माकमेव आकाशनीलं गोविन्दः। बहुभिर्कारणैः तावत् अस्माकं संस्कृतं प्रतिसप्ताहं प्रसार्यमाणं नास्ति अद्यत्वे। अत्र केचन हेतवः वैयक्तिकाः भवेयुः एवञ्च अन्यानि अपि कारणानि सन्ति। अस्तु तावत् अद्य मम कृते हर्षस्य एकः विषयोऽस्ति। तावत् अद्य अहं शशाङ्क सुवेदी वर्येण साकं सम्भाषणं करोमि। मान्य शशाङ्क सुवेदी वर्यः अद्यत्वे अमेरिकादेशे स्थापत्यशास्त्रम् अधीयानोऽस्ति। न एतस्य विषयः संस्कृतं, तथापि सजवं संस्कृतेन भाषते, उत्तमरीत्या संस्कृतव्यवहारं करोति। अमेरिकादेशः इंजीनियरिंग इति विद्यायाम् अध्ययनं, संस्कृते रुचिर् इति अहं गौरवस्य विषयम् इति पश्यामि। अस्तु तावत् अचिरमेव मम अद्यतन अतिथेः वक्तुः हार्दं स्वागतं व्याहर्तुमिच्छामि। शशाङ्कवर्य, अस्माकं संस्कृतम् इति कार्यक्रमे अस्मिन् प्रकल्पे भवतः अहं हार्दं स्वागतं व्याहरामि। नमस्कारः। बहु धन्यवादः। भवन्तं प्रियदर्शकान् च नौमि। अद्य आवयोः मिथः अत्यन्तं सहजसंवादः भवतु इति अहं चिन्तयामि। एवञ्च इत्युक्ते औपचारिकत्वं किमपि मा भूत् इति सामान्यसंवादं वयं कुर्मः। तावत् भवान् अमेरिकादेशे वासं करोति, कथमस्ति तत्रत्य नेपालिनां दशा अपि च तेषां स्थितिः कथं भवति? अमेरिकाम् आदाय यतोहि भूस्वर्गः इव परिभाषा तथा विधरीत्या जनानां बोधो दृश्यते। इत्युक्ते भुवि स्थितः कश्चन स्वर्लोकः इव जनाः चित्रयन्ति, तथा विधरीत्या लक्षणं कुर्वन्ति। भवान् कथं तत्रत्य देशस्य अनुभवं कथं करोति, अपि च तद्देशे वासं कुर्वतां नेपाली जनानां स्थितिः विषये, अपि च भवान् विदेशस्य अनुभवसन्दर्भे किञ्चित् अवबोधयतु तावत् अस्मान्। तत्र नेपालीनां दशा तु तत्र सुष्ठु एव अस्ति। तेन सर्वेपि गन्तुकामापि सन्ति। तत्र ये गताः सन्ति तेपि सुखेन जीवन्त्यपि। सुखेन जीवन्ति इत्युक्ते तत्र धनार्जनं सम्यक् तैः क्रियते। आधुनिकविषयान् ते पठित्वा सम्यक् ते स्वकार्यं सम्पादयन्तः सन्ति एव। अपि च तत्र तस्मात् तत्र तेषु विषयेषु ते पारङ्गताः सन्ति। अपि च तस्य विषयस्य ते सम्यक् ज्ञानादिकं कृत्वा ते तत्रैव कार्यं कुर्वन्तः सन्ति। तेषु कार्येषु रताः ते स्वजीवनं तत्र सम्यक् रीत्या एव पालयन्तः सन्ति। सर्वेषां तत्र सामान्या ये आवश्यकताः भवन्ति मानवानां, सामान्या ये आवश्यकता भवति ते तत्र तेषां पूरणाय तत्र समस्या नास्ति। अपि च यत्किमपि तत्र स्वकार्यं सम्यक् सम्पाद्य यः कोऽपि स्वजीवनं सहजरूपेण चालयितुं शक्नोति इति तत्र विशेषता वर्तते। तेन अहं मन्ये भूस्वर्ग इति रूपेण तत् परिभाषितं सर्वैः दृष्टमपि वर्तते। आधुनिकं सर्वमपि सौख्यं तत्र लभ्यते इति। एवञ्च पूर्वं भवान् केनडादेशे आसीत् किल? इतः पूर्वं केनडादेशेपि अधीत्य भवान् अनन्तरम् अमेरिकादेशं जगाम। सत्यं। तत्र मम कथनस्य तात्पर्यं तत्र क्षणोपि न लभ्यते स्वस्य कृते आदिनं कार्यम् अध्ययनं वा इत्थं तत्र बन्धुभिः साकं वा वार्तादिकं कर्तुम् अपि च विनोदाय कालो नावशिष्यते इति रीत्या जनाः चर्चयन्ति। तत् सत्यं किम्? तदपि सत्यमेव अस्ति। तत्र सहजता कुत्र अस्ति इत्युक्ते यदा स्वकार्यं सम्यक् सम्पाद्यते ततः यद् धनम् अर्ज्यते तद् धनेन सर्वथा तत्र जीवनाय स्वजीवनाय तत्र उपभोक्तये इत्यादिषु कार्येषु तत्र अलं भवति। तत् इत्युक्ते तस्य कृते तत्र सहजता अस्ति। परन्तु तत्र असहजता मादृशा जनाः कुत्र अनुभवन्ति इत्युक्ते यदा अस्मिन्नेव सन्दर्भे आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणां
धर्मो हि तेषाम् अधिको विशेषो अथवा ज्ञानं हि तेषाम् अधिको विशेषो ज्ञानेन हीनः पशुभिः समानः इति तत्र आहारनिद्रा भयमैथुनादिकम् इत्यस्मात् अपरं यत् चिन्तनं क्रियते ये कुर्वन्ति तेषां कृते तत्र तस्य चिन्तनाय समयः नास्ति इति समयः तत्र आविष्कर्तुं शक्यते परन्तु अन्ये ये आवश्यकाः विषयाः सन्ति तान् त्यक्त्वा तत् कर्तव्यं भवति तेन तत्र स्वस्मै समयो न लभ्यते अन्येभ्यः समयः अधिकेन दातव्यं ततः यद् अर्ज्यते तत्तु केषाञ्चन कृते सुष्ठु अपि केषाञ्चन कृते केवलं तद् यद् अर्ज्यते नु तत् धनं वा स्यात् प्रतिष्ठा वा स्यात् यत्किमपि स्यात् तद् यद् अर्ज्यते तद् अलं न भवति केषाञ्चन कृते तेन तत् कदाचित् समयस्य तत्र अल्पत्वम् अनुभूयते। एवम् अहं चिन्तयामि भवान् तत्र इंजिनियर् अस्ति किल तत् अधियानो वर्तते तत्र तत्पदवीं प्राप्तुकामो वर्तते अचिरं लप्स्यते च अहम् इंजिनियर् स्यां चेत् संस्कृतं नैव पठेयं वा अपि च अत्र रुचिमान् न भवेयं वा कश्चन इंजिनियर् वर्तते अमेरिका देशे वासं करोति चेत् तत्र समेषाम् आकर्षणं भवति भवान् तु अत्यन्तं कनियान् अपि अस्ति तत्र दर्शनेन युवको वर्तते दर्शनेन न वयसापि सर्वविधरीत्या भवान् युवकः एव कथं संस्कृतं किमर्थं भवान् तथा प्रीणाति एवञ्च संस्कृतेन वक्तुम् अत्यन्तम् आसक्तिं दर्शयति किमर्थं तत्र प्रेम्णः कारणं किमिति? अहं तावती वाग्धारा तु मदीया नास्ति एव तथापि अहं यतमानोऽस्मि यतोहि इच्छा वर्तते इच्छा किमर्थम् इति चेत् आदौ यदा अहं बाल्ये आसं तत्र अधिकं मम बाल्यं यदस्ति अहं मम पितामह्या साकं मया व्यतीतं मम बाल्यं तत्र किमभूत् तदानीं यदा सा पूजादिकं करोति स्म स्वतपः यत् स करोति स्म तदानीं तस्याः एव तत्र जानुनोरुपरि स्थित्वा यदा सा यत्किमपि करोति स्म तत्र मां समीपमेव तत्र आस्थाय सा करोति स्म तेन किमभूत् मम हृदये अस्माकं संस्कृतेर्विषये अस्माकं धर्मस्य च विषये अस्माकं यत् तत्र या व्यवस्था अस्ति या प्रक्रिया अस्ति तस्य विषये तत्र हृदि श्रद्धा आविर्भूता जाता अहं मन्ये श्रद्धा एव अस्ति यद् मम मनसि आसीत् मुख्यकारणं तु श्रद्धा एव अस्ति यतोहि आदौ यदि श्रद्धा मम मनसि नासीत् तर्हि यत् स्वल्पमपि मया संस्कृतम् अधीतं तत्र तस्याम् अधीतौ अहं गच्छेयमेव नहि तत्र अधीतये तस्य अधीतये अहं तत्र गच्छेयमेव नहि तत्र मम आदौ परिचयः एव न स्यात् यदि मम हृदि श्रद्धा न स्यात् आदौ तु इयं कथा वर्तते मम पितामही अपि बहु मां प्रेरितवती यतोहि सा संस्कृतं न जानाति तथापि तस्या एव प्रेरणया अहम् इदानीं यत् स्वल्पमपि जानामि तस्या एव प्रेरणया इदानीम् अहम् अत्रापि भवता आहूय स्थितोऽस्मि अपि च अहं तु मन्ये यत् सा यदि प्रत्यक्षं सा तद्वाक्यं तत्र सा नावदत् तथापि तत्त्वमसि महावाक्यं यदस्ति सा एव मां श्रावितवती इति अहं मन्ये तत्कारणात् भवान् संस्कृतं प्रीणाति इत्युक्ते संस्कृतेन व्यवहर्तुं संस्कृतविद्यायां तत्र प्रीतिं सन्दर्शयति आदौ तत्र सा अवस्था परन्तु यदा अहं संस्कृतपठनार्थम् अहं किञ्चित् वाल्मीकिविद्यापीठेपि गत्वा पठितवान् अस्मि तथा वा आम् तत्रापि गत्वा तत्र प्राक्शास्त्री कक्षा तत्र मया उत्तीर्णी कृता वर्तते आम् प्राक्शास्त्री कक्षाम् उदतरद् वा आम् आम् इत्थं मया ज्ञातं नासीत् तदहम् उदतरम् अपि च तत्र गत्वापि अहं ततः निवर्तनमपि भवितुं शक्नोति स्म खलु तथा न जाता तावत्पर्यन्तं मद्हृदि यत् श्रद्धा आसीत् सा कार्यम् अकरोत् सा श्रद्धा कार्यम् अकरोत् तेन अहं तत्र गतो अभूवम् ततः यत् कार्यम् अकरोत् तदस्ति संस्कृतस्य वैशिष्ट्यं माहात्म्यमेव आदौ अहं तत्र व्याकरणशास्त्रं यदा पठनस्य आरम्भं कृतवान् तत्र यतोहि गणितं यत् कार्यं कुर्यात् तदेव कार्यं तु व्याकरणशास्त्रं न कुर्यात् परन्तु तत्र व्यवस्था अस्ति प्रक्रिया अस्ति तत्तु गणितसदृशमेव मया अन्वभावि किञ्चिदपि भिन्नता नास्ति यथा तत्र ऐच्छिकगणितविषय ऑप्शनल मैथमेटिक्स इति अस्माभिः विद्यालयस्तरे पठ्यते स्म तत्र सूत्राणि भवन्ति स्म
तानि सूत्राणि प्रयुज्य अस्माभिः वामतः दक्षिणस्य वामदक्षिणयोः समीकरणस्य वामदक्षिणयोः सामान्यं तत् प्रदर्शितव्यमासीत्। तद्वदेव मया तत्रापि दृष्टं। यथा उदाहरणार्थं सरलशब्दः राम, तस्मात् सुप्रत्ययः यदा आगच्छति, रामशब्दात् सुप्रत्ययः यदा आगच्छति तद् वामतः रक्षितुं शक्यते समीकरणस्य। समीकरणस्य दक्षिणतः रामः इति तत्र स्थापयितुं शक्यते। तर्हि उभयोरपि सामान्यं दर्शनाय तत्र सूत्राणि सन्ति। प्रक्रिया तु तत्र काचिदपि तत्र तस्यां प्रक्रियायां मया भिन्नता तु तावत् न दृष्टा। तेन व्याकरणशास्त्रं मया अतीव इत्युक्ते मह्यं रोचतेपि, अपि च तदानीमपि प्राकृतिकरूपेण माम् आगच्छत् इत्येव भाति स्म तदानीम्। इत्युक्ते बीजगणितसूत्ररूपेण सूत्रशैल्या एव आरचितं भवति, आरचितं प्राप्यते पाणिनीयं व्याकरणं। सत्यं। तेन मया तत्तु एकं वैशिष्ट्यम्। अन्येपि बहवः विषयाः सन्ति। यतोहि यदा तत्र पाठ्यते स्म, एकः श्लोकः तत्र गुरुभिः पाठ्यते स्म, तदानीम् एतत्तु तत्र तस्य प्राविधिकविशेषता इति कथयितुं शक्यते। परन्तु तदा यदा दर्शनविषये अपि च साहित्यविषये गाम्भीर्यं मया कदा दृष्टम् इत्युक्ते आदिकाले एव तदानीम् एकः श्लोकः पाठ्यते स्म अस्माकं गुरुभिः। रात्रिर्गमिष्यति भविष्यति सुप्रभातं, भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः, इत्थं विचिन्तयति कोशगते दुरेफे, हा हन्त हन्त नलिनीङ्गज उज्जहार। एतं श्लोकम् अहं यदा पठामि, स्वरमाधुर्यमपि बहु सम्यक् अस्ति। धन्यवादः। अग्रे नयतु। प्रतिवारम् अहम् एतं श्लोकं यदा वदामि तदा नवो भाति अयं श्लोकः। यतोहि तत्र बहवो अर्थाः अहं तत्र इदानीं व्यक्तीकर्तुमपि न शक्नुयाम् अस्मिन् तत्र अल्पे काले। बहवो अर्थाः अतः आयान्ति इति मह्यं लगति। यतोहि अस्माकं सर्वेषामपि स्थितिः तादृशी एव इति एव कथयामि। अस्य श्लोकस्य दुरेफस्य स्थितिः या अस्ति तादृशी एव अस्माकं स्थितिर्वर्तते इति मया चिन्त्यते प्रतिवारम्। अपि च प्रति अवसरे यदा जीवने अनेकाः अवस्थाः आयान्ति, प्रतिवारं यदा अहम् एतं श्लोकं वदामि तत्र नवनवरथाः स्फुरन्ति। एतद् एकम् उदाहरणम्। अपि च अपरम् अस्ति, एतदेव अन्तिमम् अहं कथयामि, दर्शनं। तत्र गमनात् संस्कृतपठनात् अग्रे दर्शनम् इति विषयस्य इत्थमपि किमपि जगति वर्तते इत्यस्य एव मयि तत्र कश्चिदपि सङ्केतः अपि मनसि नासीत्। यदा दर्शनविषये वयं तत्र प्रविष्टाः तदानीं ईदृशी व्यवस्था कृता वर्तते। यया व्यवस्थया यदि गम्यते तर्हि सर्वैरपि एकत्र एव प्राप्यते सर्वैरपि। अपि च तत्र समेषामपि दर्शनानां तत्र उद्देश्यं किमस्ति इत्युक्ते सुखप्राप्तिः, दुःखस्य परिहारः। तस्य कृते के उपायाः भवेयुः, एतद् यत् प्रकल्पनम् अस्ति नु तत् मां बहु आकर्षति। तेन कारणात् अहं तत्र दर्शनानि अपि अध्येतुकामः अभूवम्। तेन गतोपि अहं तत्र संस्कृते जाटिल्यं दृष्ट्वापि ततः न न्यवर्तेय इति तथा मम अनुभवः अस्ति। बहु सम्यक्। एवञ्च प्रायः संस्कृतस्य आधुनिकत्वं चिन्तनीयम् इति जनाः वदन्ति। अहं किं स्यात् अधुना यदस्ति तत् आधुनिकम् इति अहम् अर्थं विदधामि तावत्। तर्हि अहं भवन्तमेव तस्य उदाहरणरूपेण भवन्तम् अन्यांश कांश्चित् अहं मित्रवरान् पश्यामि, उदाहरणरूपेण ते एव सन्ति वा इति भावयामि। संस्कृतस्य आधुनिकीकरणं नाम भवादृशानां जनानां तत्र संस्कृतेन भाषणं, संस्कृतवाङ्मये तेषां प्रीतिसम्पादनम् इति तावदेव भवेद् वा इति अहं भावयामि। अस्तु, भवान् संस्कृते आधुनिकीकरणं, संस्कृतम् आधुनिकं भवतु इति रीत्या जनाः चर्चयन्ति। को वा आशयः भवेत् तस्य, कथं व्यवहर्तव्यं वा, भोजने असने पाने इत्यादिषु सन्दर्भेषु आधुनिकत्वम् आनेतव्यं वा, संस्कृतस्य आधुनिकत्वम्
इति कम् अर्थं चिन्तयति भवान्? भवान् अहं च तत्र मिथः संस्कृतेन इदानीं ब्रुवन्तौ स्वः इत्येव अस्य आधुनिकस्य प्रमाणमस्ति। संस्कृतं सर्वथा आधुनिकमेव अस्ति इत्यत्र न संशयः कार्यः। यतोहि संस्कृते ये विषयाः सन्ति ते सर्वथापि तत्र शाश्वतविषयाः एव सन्ति। तत्र कस्मिंश्चित् काले एतद् विषयम् उपयुक्तम् आसीत्, इदानीं नास्ति इति मया इदानीं पर्यन्तं यावत् यत् स्वल्पम् अधीतं वर्तते तस्मिन् अहं तत् प्राप्तवान् नास्मि। मम अधीतौ तस्याम् अधीतौ अहं प्राप्तवान् नास्मि यत् एतद् पुरा तत्र प्रयुज्यते स्म, इदानीम् एतत् त्यक्तुं शक्यते इति तद् अहं न प्राप्नोमि। तेन संस्कृतं तु सर्वथा आधुनिकम् अस्ति एव। आधुनिकीकरणं किमर्थम् इत्यपि अहं प्रष्टुमिच्छामि, परन्तु आधुनिकीकरणं कस्मिन् पक्षे भवितुम् अर्हति इत्युक्ते अस्य प्रचाराय प्रसाराय च ये विषयाः यथा तत्र अस्य प्रचारप्रसारादिकमपि कर्तुं वयं तत्र शक्नुमः, तस्मिन् पक्षे वयम् अस्य आधुनिकीकरणम् अस्य आधुनिकता चिन्तयितुं शक्नुमः। यदा सङ्गणकादिषु सम्यक् रूपेण सर्वमपि संस्कृतस्य तत्र ज्ञानं, संस्कृतस्य विषयाः यदा सम्यक् वयं स्थापयेम, अपि च तत्र ते विषयाः सर्वैरपि इत्थमित्थं प्रयोक्तुं शक्यते इति सरलरीत्या, अतीव सरलरीत्या, यतोहि अस्माकं तत्र या गुरुकुलीयपरम्परा आसीत् सा तु इदानीं तावत् अति तत्र जवेन सर्वत्र वर्तमाना गुरुकुलीयपरम्परा नास्ति। तेन तत् कथमपि रीत्या तत् सर्वेषामपि जनानां पुरतः कथं नेतुं शक्यते इत्येव चिन्तनीयमस्ति। तस्य कृते अहं मन्ये आदौ तु संस्कृते ये रूपाणि सन्ति नु, तत्र बहवः प्रत्ययाः सन्ति, तत्र बहूनि रूपाणि भवितुम् अर्हन्ति। तत्र शब्दानां रूपं तत्र तिङां सुपां च तस्य यदि वयं स्थापनं क्वचित् कुर्मः, यथा तत्र अस्ति अपि तत्र तस्य कृते इदानीं केचित् तावत् वेब्सैट्स् इत्यादिकं अन्तर्जालेषु स्थापितानि सन्त्यपि, परन्तु तेषु मध्येपि तत्र कृदन्तशब्दानां उत अन्येपि प्रत्ययाः भवन्ति। तेषां यदि वयं तत्र सम्यक् स्थापनं कर्तुम् अस्माभिः शक्यते चेत् सर्वेषामपि सुलभाय भवति। एतत् अत्र यदा अहमपि प्रायः संस्कृतं पाठयाम्यपि, तत्रापि केचन प्रौढाः पठितुकामाः अपि भवन्ति। संस्कृतं भवान् शिक्षति अपि? आम्, अहं शिक्षामि। अपि च तत्र बालाः अपि पठितुकामाः भवन्ति। आङ्ग्लमाध्यमेन तत्र पाठितव्यं भवति, अहं तत् पाठयाम्यपि। तस्मिन् आन्लैन् माध्यमेनैव पाठनं प्रचलति। इदानीं तु आदौ तु प्रत्यक्षमपि भवति स्म। प्रायः केनडा देशे एव विद्यार्थिनः वर्तमानाः सन्ति इदानीं मम। अपि च ते किम् अनुभवन्ति इत्युक्ते तत्र संस्कृतस्य या तत्र तिङान् सुपाम् इत्यादीनां शब्दानां भाषायाः या व्यवस्था अस्ति, तां व्यवस्थां तु ते प्रायेण अवगच्छन्ति, परन्तु तत्र यत् प्रत्येकशब्दानां रूपं, प्रत्येकशब्दानां यत् तत्र कथं कुत्र प्रयोक्तव्यम् इति विषये कदाचित् ते समस्याम् अनुभवन्ति। तस्य कृते यदि किमपि अस्माभिः कर्तुं शक्यते, यत्र ते सर्वाण्यपि रूपाणि ते प्राप्नुयुः, कश्चिदपि जनः, यदा अहमपि प्राप्नुयां किञ्चिदपि रूपं वा स्यात्, तत्र कस्यचिदपि शब्दस्य अर्थः वा स्यात्, यदि अहं क्वचित् एकस्मिन्नेव स्थले तत् प्राप्नुयां चेत् तस्य कृते आधुनिकीकरणे साहाय्यं स्यात् इति अहं। मम प्रियवीक्षकाः, अद्य अहम् अमेरिकादेशे यत् स्थापत्यशास्त्रम् अधीयानो वर्तते, मम सखा शशाङ्क सुवेदीवर्यः, अमुना सह अहं संस्कृतेन कतिपय सन्दर्भेषु सम्भाषणं कुर्वन् अस्मि। अहं संवादं तावत् अग्रे नेतुम् इच्छामि। वर्य, नित्यजीवने आवश्यकीभूतानां वस्तूनाम् अपि च ये पदार्थाः अस्मदर्थं प्रत्यहम् आवश्यकत्वं वहन्ति, तेषां संस्कृते आनयनम् इत्युक्ते कश्चन विद्युत्स्तम्भे कार्यं कुर्यात्, विद्युत्स्तम्भानां समीकरणं कुर्यात्, कश्चन वृक्षान् छित्त्वा काष्ठकार्यं कुर्यात्, प्लम्बर् इति भवति, स जलस्य कार्यं कुर्यात् वा,
तेषु तान् पर्यन्तं वयं संस्कृतं कथं नयामः? कश्चन यानानि चालयन् संस्कृतगिर्भिः कथं भाषेत? इत्थं भवेत् वा संस्कृतस्य आधुनिकत्वम् इति अहं चिन्तयामि। कश्चन गृहकार्याणि कुर्यात् काचित् गृहिणी, संस्कृतेन कथं सा भाषेत? संस्कृतमपि काचित् भाषारूपेण अस्ति इति तस्याः बोधः भवेत् चेत् अस्माभिः जितं वा? संस्कृतस्य आधुनिकीकरणम् इत्थं वा इति अहं चिन्तयामि। आमां, संस्कृतस्य अधुना जनस्तरे समाजे च तस्य स्थानं यत् प्रसारितस्थानं यदि स्यात् तदा आधुनिकं संस्कृतं स्यात् इत्यपि साधु एव विचारः। एवं तर्हि भाषितव्यमेव इति आग्रहो वा? अहम् एवं विचारान् शृणोमि, तत्र भाषणेन तावत् न प्रयोजनं, शास्त्राणि रक्षितव्यानि, शास्त्राणि अध्येतव्यानि, इतरत् सर्वं केवलम् आडम्बरमात्रम्। अथवा भाषिते सत्यपि न दोषः, परन्तु भाषामात्रेण न किञ्चित् भवति, गूढो ज्ञानोपेक्षते इत्यादिरीत्यापि चर्चयन्ति। हठधर्मिता किमर्थं भाषणसन्दर्भे एव? यतोहि भवता मया विमलदर्शनेन च समीपकाले एव एकं सम्भाषणं कृतम् आसीत्, तस्य टिप्पणी मध्येपि केचित् मां पृष्टवन्तः सन्ति। किं भक्तिसन्दर्भेऽस्मिन् भवान्? आम्, भाषितव्यं किमर्थम्? अस्य कृते तत्र सामान्यमेव उदाहरणं यः तथा ब्रूते तत्र तं प्रति मम प्रश्नः। यदि संस्कृतस्य प्रचारः स्यात् अथवा संस्कृतस्य रक्षा स्यात्, संस्कृते यद् ज्ञानम् अस्ति तस्य कथं तस्य रक्षणं स्यात् इति सन्दर्भे तु इदानीं समस्या नास्ति। यतोहि संस्कृते यद् ज्ञानमस्ति तत्तु संरक्षितमेव अस्ति पूर्वस्मात् एव। यतोहि इदानीं तु बहुविषु भाषासु संस्कृतग्रन्थानाम् अनुवादः अपि कृतः वर्तते। तर्हि तु तद् ज्ञानं तु संरक्षितमेव, तत्र तु समस्या नास्ति। परन्तु संस्कृतस्य एव संरक्षणं कथं स्यात् यदि संस्कृतेन वयं न व्यवहरामः? एषः प्रश्नः। अपि च अधिके जनाः संस्कृते तत्र रुचिं तत्र विदधेयुः, तत्र रुचिं कुर्युः इति यदि आशा मनसि वर्तते, तस्याः आशायाः पूर्तिः कथं स्यात्? तस्य प्रचारस्य सरलतमोपायः कः अस्ति? सम्भाषणादृते। एषः मम प्रश्नः अस्ति। यतोहि अहम् एकम् उदाहरणं ददामि इदानीं भवते। तत्र मम बहूनि मित्राणि सन्ति। यैः सह अहं संस्कृतेन एव भाषे। तत्र केनडादेशं गत्वापि तत्र संस्कृतभारती सम्यक् कार्यं करोति। तत्रापि संस्कृतस्य वक्तारौ मिलन्ति वा? आम्, संस्कृतस्य वक्तारौ मिलन्ति। अस्माकं हर्ष ठाकर महोदयः अस्ति, यः मां बहु प्रेरयति। मां तत्र अहमेव कदाचित् समयाभावात् वा केनचित् कारणेन अहं प्रतिकार्यं तस्य तस्य उत्तरं दातुं न शक्नोमि, परन्तु स मां बहु प्रेरति। अपि च स तत्र बहुत्र योजयितुम्, अपि च इत्थमित्थं संस्कृतस्य कार्यं स्यात् इति स्वपक्षे सङ्गणकक्षेत्रे स कार्यं करोति। स्वपक्षे सम्यक् कार्यं कुर्वन् अपि न जाने अहं स कथं समयं प्राप्नोति। संस्कृताय अपि बहूनि कार्याणि स करोति, बह्व्यः कक्षाः स सम्पादयति, स तथा करोति। स मया तत्र गमनादेव आहूतः आसीत्। तदानीम् अहं यदि तेन सह आङ्ग्लेनैव यदि ब्रूयां, तर्हि यः सम्पर्कः तेन सह इदानीं मम अस्ति स न जायते स्म इत्यत्र न संशयः। एकम् उदाहरणम्। अपरञ्च उदाहरणं, अन्यानि ये मित्राणि सन्ति, यैः सह यदा अहं तत्र भवामि, केनडादिदेशेषु यदा अमेरिकादिदेशेषु भवामि, तदानीं यदा अहं फोनवार्ताम् उत दूरवाणीं तैः सह करोमि, तदानीं यदा अहं संस्कृते ब्रवीमि, मत्परितः जनाः भवन्ति खलु, ते श्रुत्वा ये केपि भारतीयमूला सन्ति, ते तु किञ्चित् तु अवगच्छन्ति एव एषा भाषा संस्कृता स्यात् इति। ते जानन्त्येव। तदा ते पृच्छन्ति मां। लोकयाने बहुवारम् एतद् घटितं वर्तते मया सह। यदा अहम् अन्यैः सह संस्कृतेन वदामि दूरवाण्यां, तदानीं ते आहूय कदा एतद् दूरवाणीं रक्षेत्, ततः अहम् अनेन सह ब्रूयाम्
किं कथयन्ति प्रथमवारं जीवने मया श्रुतं कश्चित् केनचित् सह दूरवाण्यां संस्कृतेन संवादमेव करोति इति संवादमेव करोति इति प्रथमवारं मया दृष्टं। यदा कश्चित् इत्थं ब्रूते स तु गत्वा स्वगृहे गत्वा वा कुत्रचित् अन्यत्र गत्वा अन्यानि तत्र स्वस्य मित्राणि अपि स ब्रूयुः न वा यत् कश्चित् संस्कृते ब्रुवाणः आसीत् तर्हि संस्कृतस्य प्रचारस्य तत्र भाषणाद्रिते अन्यतमः कः तत्र उपायः भवेत्? उपायान्तरं तावत् नास्ति इति। उपायान्तरं तु भवितुं शक्नोति, तत्र बहवः उपायाः, बलिष्ठं किमपि बलिष्ठम् उपायम् एतस्मात् अन्यत् अहं न पश्यामि, तेन भाषितव्यम्। सत्यं तद् अस्ति, तद् अस्माकं जयोपि। अहं किञ्चित् वदामि प्रियमित्र, तावत् भाषिकं यत् आन्दोलनं भारतदेशे 1983 मध्ये यथा प्राचलत् तदा जो संस्कृतभारतीद्वारा एतस्य आन्दोलनस्य कर्तृत्वम् ऊढमासीत्। तस्मिन् अवसरे अज्ञैः साकमपि ते संस्कृतेन भाषन्ते। मया कतिपय विश्वासादिभिः सह, जनार्दन हेगडे इत्यादिभिः सह मया संवादः कृतो वर्तते। ते अज्ञैः साकमपि यथा औषधालयं गत्वा विपण्याम् औषधविक्रेत्रा साकं संस्कृतेन वदन्ति, स किमपि न जानाति, किं कर्तव्य विमूढः सन् तिष्ठति। अनन्तरं पुनः हिन्द्या वा प्रादेशिकभाषया ते व्यवहृत्य औषधं स्वीकुर्वन्ति। परन्तु तद्वारा किम् अभूत् इति चेत् तद्वारा संस्कृतमपि काचित् व्यवहारभाषा इति बोधो भूतः इति अस्माकं जयः इति। समयः अल्पो वर्तते। तावत् प्राध्यापकाश्च केचन संस्कृतेन न भाषन्ते इति महत् विडम्बनं वर्तते। इत्थम् अस्ति वा, परन्तु इदानीं बहु दूरपर्यन्तं गच्छेयं वा इति वर्तते। मम कालः इदानीं किञ्चित् अल्पायते, अतः भवान् स्तुतिं वा एकं प्रेमश्लोकं वा तदा यदा भवान् मया अमिलत् तद्दिने भवता भीष्मस्तुति वा इति बहु उत्तमतया गीतमासीत्। इदमेव इति न, किमपि स्तोत्रं वा श्लोकं वा भवान् श्रावयतु, यतोहि स्वरमाधुर्यमपि अद्य तु मम एवं श्रोत्रपुटं प्राविशत्। वदतु तावत्। आं तर्हि भीष्मस्तुतिरेव मया तत्र बहु प्रिया स्तुतिर्वर्तते मदीया। तेन तस्या एव स्तुतेः तत्र द्वौ श्लोकौ वदामि। तर्हि श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भव प्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या। अस्य पुष्पिताग्रा छन्दसः मह्यं लयः अतीव रोचते। बहु उत्तमतया गायति भवान्। मम तद्दिनेपि गीतम् आसीत्, परन्तु यावत् अद्य स्वरमाधुर्यम् अनुभवामि। एतस्य पूर्णतां भवान् तथा कुर्यात्, एतत् पूर्णं गायतु तावत्। इतः परम् एतस्य अत्र तु समयपरिधिर्भवति। अनन्तरं काफी पेयं वयं आवां पिबावः तत्र वा कुत्रचित् स्थित्वा, अथवा अस्यापि महानसमस्ति अस्माकं दूरदर्शनकेन्द्रस्यापि, तत्रापि भवेत् वा, ऐकान्ते कुर्मः, तदा पूर्णतया श्रावयतु। अस्तु। एवञ्च प्रियवर्य, तत्र किञ्चित् इतोपि अवशिष्टं वा भवता वक्तव्यं वा कोऽपि विषयः अस्ति चेत् अन्तिमे, अहं केवलं प्रश्नेषु एव त्वां न निर्बन्धामि, तथा वदतु। संस्कृतस्य विषये यदा मया उक्तं तत्र एतत् माहात्म्यम् अत्र संस्कृतस्य दृष्ट्वा अहम् आकृष्टोऽस्मि इति, तत्तु अस्ति एव। परन्तु ये जानीमः, इदानीं संस्कृतस्य माहात्म्यम् उक्त्वा सर्वान् अपि तद् बोधयित्वा एव संस्कृतं प्रति तेषाम् आकर्षणं कार्यम् इति, तेन तत्र बलिष्ठमार्गोऽस्ति इति अहं न मन्ये। तद् मार्गं यत् संस्कृतस्य माहात्म्यं प्रायः जनाः जानन्ति, ये ज्ञातव्यमस्ति ते जानन्ति। इदानीं माहात्म्यम् उक्त्वा नहि, परन्तु अन्यान् बोधयित्वा नहि, स्वयम् अवगम्य तस्य संस्कृतस्य प्रचारः कार्यः इति। अन्यान् बोधयितुम्, अन्यान् अवगमयितुं तु काठिन्यमस्ति खलु, परन्तु स्वयम् अवगन्तुं तु
शक्यते तेन संस्कृते ये ग्रन्थाः सन्ति ये विषयाः सन्ति तेषां वयम् अध्ययनं कुर्मः सम्यक् इदानीं तत्र भूतिविषये वयम् अधिकम् अविचिन्त्यैव तत्र भूतिं न अननुगत्य वयं किं कुर्मः इदानीं मेधाम् अनुगच्छामः इति मम अनुरोधः वर्तते सर्वेषामपि संस्कृतज्ञातारां समीपे मम अनुरोधः कः अस्ति इत्युक्ते इदानीं संस्कृतविषये यदा वयं चर्चां कुर्मः तस्य वयम् अध्ययनं कुर्मः अध्यापनात् अधिकम् अध्ययनस्य आवश्यकता अस्मिन् काले वर्तते तेन वयम् अवगमयनात् अपि अधिकम् अवगमनसम्बन्धे वयं चिन्तयेम इति मम अनुरोधः अस्ति अपि च भाषितव्यमेव किमर्थम् इति तु मया उक्तमेव संस्कृतप्रचारस्य सर्वे बहवः उपायाः सन्ति सर्वेषु अपि उपायेषु अन्यतमः उपायः बलिष्ठ उपायः भाषणमेव अस्ति तेन भाषितव्यम् इदानीं तत्र एतं कार्यक्रमं ये केऽपि पश्यन्ति ते यदि मां जानन्ति क्वचित् ते मां पश्यन्ति चेत् कृपया अहं सर्वथापि संस्कृतेन भाषितुम् उद्घाटितोऽस्मि यदा कदापि अहं क्वचिदपि यदि दृश्येय तर्हि माम् आहूय आनन्देन संस्कृतेन भाषितुं शक्यते तत् अहं तत्र अन्यथा न गृह्णामि यथा केचन गृह्णीयुः यत् तत्र वक्तव्यं संस्कृतेन किमर्थम् एतत्तु नाटकमेव इतीव ये तत्र केचित् पश्यन्ति चेत् तेषां पुरतः मम अनुरोधः अहं तथा न पश्यामि अहं तथा न चिन्तयामि कृपया आगत्य मया सह संस्कृतं ब्रुवन्तु इति नाटकं चेदपि तत् रमणीयं नाटकं किल अस्मभ्यं तत् नाटकम् अत्यन्तं रोचते इति किमपि क्रान्तिकारी परिवर्तनं संस्कृते आनेतव्यं वर्तते एवं च संस्कृतविषयेन संस्कृतेन वक्तव्यम् इति संस्कृतविषये तु यः कोऽपि ब्रूयादेव योऽपि कोऽपि अस्मान् अवबोधयति एव संस्कृतविषये वदतु इति उक्ते सति कोऽपि जनः सम्यक् प्रवचनं करोति अतः वदतु एकं विषयम् अहम् अत्र योजयामि तत्र भवान् अहं च नेपाली भाषामपि अवगच्छेव तेन आवयोः संवादस्तु नेपाल्यापि कर्तुं शक्यत एव समस्या नास्ति परन्तु यदा अहं तत्र आसम् एकं मित्रं तत्र स दक्षिणभारते क्वचित् गुरुकुलीयछात्रः आसीत् स ततः एव संस्कृतम् अध्यगीषि अपि च तेन कारणेन यदा अहं तेन सह वार्तां कृतवान् आङ्ग्लेन अपि कर्तुम् अहं शक्ये स्म परं न कृतं तथा मया संस्कृतेन यदा वार्ता कृता आङ्ग्लभाषापि केषाञ्चन अन्येषामेव भाषा वर्तते परन्तु तत्र संस्कृतेन आवयोः संवादः जातः इति सोऽपि कस्मिन् अन्यस्मिन् देशे वर्तमानः जनः अहमपि अन्यस्मिन् देशे वर्तमानः जनः आवयोः संवादः केन जातः संस्कृतेन जातः तर्हि तत्र सम्पर्कस्तु कश्चित् भिन्नः जातः खलु मनसः प्रीतिरपि वर्तते कश्चन दृढीयान् स्नेहसम्बन्धः स्थापितो भवति सत्यं तेन कारणेन अपि भाषितव्यम् इत्येव मम अनुरोधः अस्तु तावत् दूरतः विरामं स्वीकृत्य विरामदिने नेपालम् आगतो भवान् अस्मदर्थमपि स्नेहं समयं च प्राददात् दूरदर्शनकेन्द्रं प्रति स्वयं सोत्साहम् आगच्छत् भवान् तदर्थम् अहं भवते हार्दं कार्तज्ञं विनिवेदयामि धन्यवादः तावत् बहु धन्यवादः दूरदर्शनाय भवते च मां तत्र आहूतवान् इति महान् तत्र मम मोदः अस्माकं प्रियवीक्षकाः अद्य शशाङ्क सुवेदी महाभागेन साकं मम मित्रेण सह संवादः मया विहितो वर्तते अस्माकं संस्कृतमिति कार्यक्रमस्य विषये संक्षिप्य किञ्चित् वच्मि प्रायशः नैरन्तर्येण इयं शृङ्खला प्रचलेत् इति ममापि विचारो वर्तते परन्तु अहमपि कश्चन जनोऽस्मि इति कारणात् मम वैयक्तिकाः केचित् पक्षाः भवन्ति अहं दूरदर्शनकेन्द्रस्य व्यवस्थापकेभ्यः अपि बहुवारं प्रावोचम् उक्तवान् च अस्मि अतः न जाने कार्यक्रमः नैरन्तर्येण गच्छेत् न वा
अतिथेः वक्तुः वक्तॄणां वा अभावो न भवति। कथञ्चित् भारतवर्षे आविश्वं ये सन्ति वीडियो चित्रमाध्यमेन तैः साकमपि संवादः कर्तुं शक्यते। नेपालेपि इतोपि अत्यन्तं गुरवः प्राध्यापकाः ये संस्कृतेन सुष्ठुतया भाषन्ते तैः सह अपि संवादः जातो नास्ति। पूर्वं ये आगता नूतनान् अभिनवान् विषयान् स्वीकृत्य तैः सह अपि पुनरपि संवादः कर्तुं शक्यते। अतः अतिथीनां विषये चिन्ता नास्ति, परन्तु तादृशा केचित् विषयाः सन्ति। अतः येषां कारणात् नैरन्तर्येण एषः कार्यक्रमः युष्माकं दृष्टिपथम् आगच्छन्नास्ति। मन्ये भगवान् समीचीनं कुर्यात्, तथाविध सौष्ठवम् अस्माकम् आगच्छेत्। अस्तु, अद्यतनकार्यक्रमम् अहम् अत्रैव विरमयितुं वाञ्छामि। मम अतिथये हार्दं धन्यवादं च विज्ञाप्य अस्तु, भवतां समेषां दिनं सुदिनं भवतु। जयतु संस्कृतं, जयतु नेपालदेशः। धन्यवादः।